नमः अभिवादये अहम् अस्मि पुष्पा पंडित गिरीशाचार्य पुरोहितकोप्पल संस्कृत रसास्वाद पक्षतः अयम् दीपावली महोत्सवः भवत् कृते भवत् परिवार कृते क्षेम स्थैर्य विजय आयुः आरोग्य ऐश्वर्य अभिवृद्धिकारकः भवतु अपि च श्री सद्गुरु कृपा अप्रसादेन सकल दुःख निवृत्ति द्वारा आध्यात्मिक प्रगति ही श्री भगवत प्राप्ति च भवतु इति प्रभु श्री राम चरणयोः प्रार्थयामि शुभं भवतु सर्वेषां दीपावल्याः सहार्दिक शुभाशयाः शुभ दीपावली विश्वहिताय संस्कृतम् सकार्यं वदति जयतु संस्कृत रसास्वाद जयतु संस्कृतम् जयतु भारतम् पठामि संस्कृतम् नित्यम् वदामि संस्कृतम् सदा ध्यायामि संस्कृतम् सम्यक् वन्दे संस्कृतमातरम् धन्यवादः।